नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। आदि शिव समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यन्तां वंदे गुरु परंपराम्। अस्मत् विद्या गुरूणां चरणारविन्दयोः पूज्यानां स्वामी चरणानां पाद पद्मयोश्च साष्टांगं प्रणिपत्य अस्याः अन्ताराष्ट्रीय कार्यशालायाः यः विषयः निर्धारितः वर्तते सः विषयः वर्तते अर्थवद धातुरप्रत्ययः प्रातिपदिकम् इति सूत्र विषये शतकोटिः। यथामति प्रतिपीत्सूनां प्रतिपत्ति सौकर्यार्थं शतकोटेः उपस्थापनं मया करिष्यते। चतुष्पदात्मकं प्रातिपदिक संज्ञा विधायकम् अधः सूत्रं वर्तते। अर्थवत् इति प्रथमान्तं पदम्, अधातुः इति प्रथमान्तं पदम्, अप्रत्ययः इति प्रथमान्तं पदम्, प्रातिपदिकम् इति प्रथमान्तं पदम्। चतुष्पदात्मकम् इदं सूत्रं वर्तते। सूत्रार्थ संपादन वेलायां दीक्षितैः अस्य सूत्रस्य अर्थः उक्तः। धातुं प्रत्ययं प्रत्ययान्तं च वर्जयित्वा अर्थवत् शब्दस्वरूपं प्रातिपदिक संज्ञं स्यात्। अत्र शतकोटेः उपस्थापनात् प्राक् एतादृशः सूत्रार्थः कथं निष्पद्यते इति अवश्यमेव अस्माभिः ज्ञेयं वर्तते। यतोहि भगवता पाणिनिना अस्मिन् सूत्रे धातु पर्युदासः प्रत्यय पर्युदासश्च कृतो वर्तते, किन्तु प्रत्ययान्त पर्युदासः नैव सूत्रे भगवता पाणिनिना कृतो वर्तते। अतः
प्रत्ययान्त पर्युदासस्य लाभः कथं भवति, किंच तस्य प्रयोजनं, प्रत्ययान्त पर्युदास स्वीकारे किमस्ति प्रमाणम् इति आवश्यमेव अस्माभिः ज्ञेयं वर्तते। तत्र न धातुः अधातुः इति नए तत्पुरुष समासः, अत्र लाघवात् पर्युदासः एव वर्तते, एवंच न प्रत्ययः अप्रत्ययः अत्रापि नए तत्पुरुष समासः। पर्युदासः कथमस्ति, प्रसज्य प्रतिषेधो कथं न वर्तते इति विशिष्य यदा धातु पर्युदास विषये अस्माभिः चर्चा करिष्यते तदानीं विचारयिष्यते। इदानीं विचारणीयः विषयः वर्तते सूत्रार्थः। तत्र शब्दस्वरूपम् इति अस्मिन् सूत्रे अध्याहार्यं वर्तते। शब्दस्वरूपे एव अर्थवद् इति विशेषणम्, अधातु इति विशेषणम्, अप्रत्यय इति विशेषणम्, एवंच प्रत्ययान्त तदादि इति विशेषणम्। तर्हि अधुना सूत्रार्थः कीदृशः जायते, तर्हि अधातुः इत्यत्र नए तत्पुरुष समासः वर्तते। वैयाकरणानां नये समासे विशिष्टे एव शक्तिः स्वीक्रियते। एकार्थी भाव रूपा शक्तिः समासादिषु वृत्तिषु स्वीक्रियते। एवंच वैयाकरण नये विशिष्ट शक्ति स्वीकारात् अधातु इति पदस्य धातुत्वावच्छिन्न प्रतियोगिताक भेदवत् अयम् अर्थः। एकार्थी भाव शक्त्या ये व्यपेक्षावादिनः वर्तन्ते ते विशिष्टे शक्तिं नैव स्वीकुर्वन्ति, तथा च तेषां नये नयर्थः भेदः, तस्य नयः भेदवती लक्षणा, एवंच पदार्थैक देशे भेदे धातोः प्रतियोगिता संबंधेन अन्वयः, तथा च भेद धातु प्रतियोगिक भेदवत् अयम् अर्थः अधातु पदस्य लब्धः। तस्य अभेद संबंधेन शब्द स्वरूपे अन्वयः। यदा नयः भेदार्थकत्वमेव वर्तते तदा नयर्थ भेदे धातोः प्रतियोगिता संबंधेन अन्वयः, भेदस्य च शब्द स्वरूपे स्वरूप संबंधेन अन्वयः। वैयाकरणानां नये यतः एकार्थी भाव महिम्ना अधातु शब्देनैव धातुत्वावच्छिन्न प्रतियोगिताक भेदवत् अयम् अर्थः लब्धः, तस्य अभेद संबंधेन शब्द स्वरूपे अन्वयः। एवमेव अप्रत्यय इत्यस्यापि एकार्थी भाव महिम्ना प्रत्यय प्रतियोगिक भेदवत् अयम् अर्थः, तस्य स्वरूप संबंधे अभेद संबंधेन शब्द स्वरूपे अन्वयः। पूर्वोक्त रीत्या नयः यदा भेदार्थकत्वमस्ति तदा नयर्थ भेदे प्रतियोगिता संबंधेन प्रत्ययस्य अन्वयः, प्रत्यय प्रतियोगिक भेदस्य च स्वरूप संबंधेन
शब्दस्वरूपे अन्वयः। यदा नयः लक्ष्यार्थकत्वं वर्तते तदा नयपदेन भेदवत् पदार्थः उपस्थाप्यते। तस्यैक देशे भेदे प्रत्यय पदार्थस्य प्रतियोगिता संबंधेन अन्वयः तथा च लक्षणा स्वीकार पक्षे अप्रत्यय इत्यस्य प्रत्यय प्रतियोगिक भेदवत् अयम् अर्थः तस्य अभेद संबंधेन शब्द स्वरूपे अन्वयः। एवमेव प्रत्ययान्त भेद अयम् अर्थः सिद्धांत कौमुद्याम् उक्तः तस्य प्रत्ययान्त तदादि प्रतियोगिक भेदः अयम् अर्थः विवक्षितो वर्तते इति अनुपदमेव वक्ष्यते। तथा च प्रत्ययान्त तदादेः प्रतियोगिता संबंधेन नयर्थ भेदे अन्वयः भेदस्य च स्वरूप संबंधेन शब्द स्वरूपे अन्वयः। यदा नयः लक्ष्यार्थकत्वमस्ति तदा लक्ष्यार्थैक देशे भेदे प्रतियोगिता संबंधेन प्रत्ययान्त तदादे अन्वयः। एवंच प्रत्ययान्त तदादि प्रतियोगिक भेदवत् पदार्थस्य अभेद संबंधेन शब्द स्वरूपे अन्वयः। अर्थवतश्च शब्द स्वरूपे स्वरूप संबंधेन अन्वयः। तथा च धातु प्रतियोगिक भेदः स्वरूप संबंधेन शब्द स्वरूपे विशेषणम्। नयः भेदवत् लक्ष्यार्थकत्व पक्षे धातु प्रतियोगिक भेदवत् पदार्थः अभेद संबंधेन शब्द स्वरूपे अन्वेति। एवंच यस्य यत्र अन्वयः क्रियते तद् विशेषणं भवति। तर्हि धातु प्रतियोगिक भेदवत् पदार्थस्य अभेद संबंधेन शब्द स्वरूपे अन्वयः यदा तदा धातु प्रतियोगिक भेदवत् पदार्थः स्वरूप संबंधेन शब्द स्वरूपे विशेषणं भवति। यद् विशेषणं भवति स एव प्रकार इत्युच्यते। प्रकारे प्रकारता तिष्ठति, विशेष्ये विशेष्यता तिष्ठति। प्रकारतायाः अवच्छेदकः कश्चन संबंधः, प्रकारतायाः अवच्छेदकश्च कश्चन धर्मः इति नियमः। एवंच यदि धातु प्रतियोगिक भेदवत् पदार्थः विशेषणम् अस्ति अभेद संबंधेन शब्द स्वरूपे तदा प्रकारतावच्छेदक संबंधः अभेद संबंधः। प्रकारतावच्छेदक धर्मः धातु प्रतियोगिक भेदवत्वम् तथा च अभेद संबंधावच्छिन्न प्रकारता धातु प्रतियोगिक भेदवन् निष्ठा प्रकारता। प्रकारतावच्छेदकः धर्मश्च वर्तते धातु प्रतियोगिक भेदवत्वम्। एवंच धातु प्रतियोगिक भेदवत्व धर्मावच्छिन्नापि प्रकारता तथा च अभेद संबंधावच्छिन्न धातु प्रतियोगिक भेदवत्वावच्छिन्न प्रकारता निरूपिता विशेष्यता शब्द स्वरूप निष्ठा विशेष्यता एतावत् पर्यन्तम् आगतम्। अधुना अप्रत्यय इत्यस्यापि यदा नयः भेदार्थकत्वमेव वर्तते तदानीं तु प्रकारतावच्छेदक संबंधः प्रकारतावच्छेदक धर्मश्च भिद्यते। यतो हि नयः यदा भेदार्थकत्वमस्ति तस्मिन् पक्षे धातु प्रतियोगिक भेदस्य स्वरूप संबंधेन शब्द स्वरूपे विशेषणात् स्वरूप संबंध एव प्रकारतावच्छेदक संबंधो भवति। धातु प्रतियोगिक भेदत्वञ्च प्रकारतावच्छेदक धर्मः तस्मिन् पक्षे स्वरूप संबंधावच्छिन्न
धातु प्रतियोगिक भेदत्वावच्छिन्न प्रकारता निरूपिता विशेष्यता शब्द स्वरूप निष्ठा इति ज्ञेयम्। एवमेव प्रत्यय पदार्थस्य आचार्य भवतां ध्वनिः न आयाति। इदानीं श्रूयते? हाँ, इदानीं श्रूयते। हाँ, एवमेव अप्रत्यय पदार्थस्य विशेषणत्वमस्ति। पूर्वोक्तरीत्या यदा नयः भेदार्थकत्वं तदा प्रकारतावच्छेदक संबंधः स्वरूप संबंधः, प्रकारतावच्छेदक धर्मश्च प्रत्यय प्रतियोगिक भेदत्वं, तथा च अस्मिन् पक्षे स्वरूप संबंधावच्छिन्न प्रत्यय प्रतियोगिक भेदत्वावच्छिन्न प्रकारता निरूपित विशेष्यता शब्द स्वरूप निष्ठा। एवमेव प्रत्ययांत तदादि स्वरूप संबंधावच्छिन्न प्रत्ययांत तदादि प्रतियोगिक भेदत्वावच्छिन्न प्रकारता निरूपिता विशेष्यता शब्द स्वरूप निष्ठा। यदा नयः भेदवद् अयम् अर्थः लक्षणया स्वीक्रियते तदा अभेद संबंधावच्छिन्न प्रत्यय प्रतियोगिक भेदवत्वावच्छिन्न प्रकारता निरूपित विशेष्यता शब्द स्वरूप निष्ठा, अभेद संबंधावच्छिन्न प्रत्ययांत तदादि प्रतियोगिक भेदवत्वावच्छिन्न प्रकारता निरूपिता विशेष्यता शब्द स्वरूप निष्ठा। एवंच स्वरूप संबंधावच्छिन्न अर्थवत्वत्वावच्छिन्न प्रकारता निरूपिता विशेष्यता शब्द स्वरूप निष्ठा। शब्द स्वरूपं प्रातिपदिक संज्ञायाः उद्देश्यं भवति, अतः उद्देश्यता शब्द स्वरूपे वर्तते। तन्निरूपित विधेयता प्रातिपदिक संज्ञायाम् अस्ति। तथा च अधुना यः सूत्रार्थः कृतः तस्य बोधः शाब्दबोधः कीदृशः जातः तर्हि अहं क्रमशः वदामि। यदा नयः भेदार्थकत्वम् अस्ति, भेदवद् अर्थकत्वं वा वर्तते तदा क्रमशः वदामि। अधुना भेदार्थकत्व पक्षे स्वरूप संबंधावच्छिन्न धातु प्रतियोगिक भेदत्वावच्छिन्न प्रकारता निरूपित अथ च स्वरूप संबंधावच्छिन्न प्रत्यय प्रतियोगिक भेदत्वावच्छिन्न प्रकारता निरूपित स्वरूप संबंधावच्छिन्न प्रत्ययांत तदादि प्रतियोगिक भेदत्वावच्छिन्न प्रकारता निरूपित स्वरूप संबंधावच्छिन्न अर्थवत्वत्वावच्छिन्न प्रकारता निरूपित विशेष्यता शब्द स्वरूप निष्ठा। तादृश विशेष्यता समानाधिकरण उद्देश्यता निरूपित विधेयतावत् प्रातिपदिकम इति सूत्रजन्य वाक्यार्थबोधः। यदा नयः भेदवती लक्षणा तस्मिन् पक्षे अभेद संबंधावच्छिन्न धातु प्रतियोगिक भेदवत्वावच्छिन्न प्रकारता निरूपित अभेद संबंधावच्छिन्न प्रत्यय प्रतियोगिक भेदवत्वावच्छिन्न प्रकारता निरूपित अभेद संबंधावच्छिन्न प्रत्ययांत तदादि प्रतियोगिक भेदवत्वावच्छिन्न प्रकारता निरूपित
स्वरूप संबंधावच्छिन्न अर्थवत्त्वावच्छिन्न प्रकारता निरूपित विशेष्यता शब्द स्वरूप निष्ठा तादृश विशेष्यता समानाधिकरण उद्देश्यता निरूपित विधेयतावत् प्रातिपदिक कर्तृक सत्ता इति व्यापार मुख्य विशेष्यकः शाब्दबोधः सूत्रस्य यः अर्थः भट्टोजिदीक्षितैः अंगीकृतः तेन अर्थेन अत्र लभ्यते। इदानीं प्रश्नः यत् भगवता पाणिनिना प्रत्यय पर्युदासः कृतः वर्तते, प्रत्ययान्त पर्युदासः न कृतः वर्तते, तर्हि अस्य प्रत्ययान्त पर्युदासस्य कथं लाभः भवति, अथ च तस्य किं प्रयोजनं वर्तते, अथ च प्रत्ययान्त तदादि पर्युदासे किं प्रमाणमस्ति। तर्हि यः प्रत्यय पर्युदासः वर्तते, प्रत्यय पर्युदास इत्युक्ते अप्रत्यय इति पर्युदासः, अप्रत्यय घटक प्रत्यय पदस्य आवृत्तिः क्रियते, एवंच अप्रत्यय प्रत्यय इति आगतम्। अधुना आवृत्तं प्रत्यय पदं प्रत्यय मात्र वृत्ति विषयता प्रयोजकं भवति। प्रत्यय मात्र वृत्ति विषयता प्रयोजकम् इत्यस्य कः आशयः, यत् पदं केवलं प्रत्ययमेव बोधयति, प्रत्ययातिरिक्तं प्रातिपदिकं धातुं वा न बोधयति, तत्पदं प्रत्यय मात्र वृत्ति विषयता प्रयोजकम् इति कथ्यते। तर्हि अत्र प्रत्यय इति पदं पाणिनी संकेत संबंधेन प्रत्यय पदवतः अनादीन् बोधयति, तदतिरिक्तं किंचित् प्रातिपदिकं कंचन धातुं वा न बोधयति इति कृत्वा आवृत्तं प्रत्यय पदं प्रत्यय मात्र वृत्ति विषयता प्रयोजकं जातम्। तथा च एका परिभाषा वर्तते, प्रत्यय ग्रहणे यस्मात् स विहितस्तदादेस्तदन्तस्य ग्रहणम्। अस्याः परिभाषायाः अर्थः प्रत्यय मात्र वृत्ति विषयता प्रयोजक पद घटिते शास्त्रे तदादेः इत्युपतिष्ठते। यदा प्रत्यय मात्र वृत्ति विषयता प्रयोजकं पदं प्रथमान्तं भवति तदा तदादिः इति प्रथमान्तम् उपतिष्ठते। यदा पंचम्यन्तं भवति तदा तदादेः इति पंचम्यन्तम् उपतिष्ठते। यदा सप्तम्यन्तं भवति तदा तदादौ इति सप्तम्यन्तम् इत्युपतिष्ठते। अत्र प्रत्यय मात्र वृत्ति विषयता प्रयोजकं पदं प्रत्यय इति पदं वर्तते। तत्पद घटितं शास्त्रम् अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति शास्त्रम्। अस्मिन् शास्त्रे प्रत्यय मात्र वृत्ति विषयता प्रयोजक पद घटिते शास्त्रे तदादिः इत्युपतिष्ठते इत्यर्थिकया प्रत्यय ग्रहणे यस्मात् स विहितस्तदादेस्तदन्तस्य ग्रहणम् इत्यनया परिभाषया तदादिः इत्यंशः उपतिष्ठते। तथा च इदानीं वाक्य योजना जाता अर्थवत् अधातु अप्रत्यय प्रत्यय तदादि इति वाक्य योजना जाता। उपस्थितः तदादिः विशेष्यं भवति, तत्र
अभेद संबंधेन विशेषणं भवति प्रत्यय पदार्थः। तथा च एकं सूत्रं वर्तते येन विधिस्तदन्तस्य इति सूत्रं। तस्य सूत्रस्य अर्थः अभेद संबंधावच्छिन्न प्रकारता प्रयोजकं पदम् आत्मान्तस्य बोधकं भवति इत्युक्ते तदन्तस्य बोधकं भवति। तर्हि तदादिः इति विशेष्यं वर्तते, तत्र प्रत्यय इति विशेषणम् अस्ति। प्रत्यये विशेषणता अर्थात प्रकारता वर्तते। प्रकारतावच्छेदक संबंधः अभेद संबंधः, यतोहि तदादि पदार्थे अभेद संबंधेन प्रत्यय पदार्थस्य विशेषणात् प्रत्ययनिष्ठ प्रकारतायाः अवच्छेदको धर्मः अभेद संबंधः, अवच्छेदकः संबंधः अभेद संबंधः। एवंच अभेद संबंधावच्छिन्न प्रकारता प्रयोजकं पदं प्रत्यय इति पदं तत् आत्मान्तस्य प्रत्ययान्तस्य बोधकः बोधकं भवति। एवंच येन विधिस्तदन्तस्य इति सूत्रेण तदादि विशेष्यक तदन्त विधौ प्रत्ययान्त तदादि अयम् अर्थः लभ्यते। तस्य प्रत्ययान्त तदादेः प्रतियोगिता संबंधेन नयर्थ भेदे अन्वयः तथा च अयं प्रत्ययान्त तदादि प्रतियोगिक भेदः अर्थः लभ्यते इति अस्माभिः ज्ञायते। अथ च बहुषु टीका ग्रंथेषु ये अयं सरणिः प्रतिपादितो वर्तते। तत्र भवतां संदेहः स्यात् यत् अधुना आवर्त्यतान्नाम अप्रत्यय घटकं प्रत्यय इति पदम्, किन्तु अप्रत्यय इति पदं समस्तं वर्तते। तर्हि समासे एकार्थी भाव रूपा शक्तिः अंगीक्रियते। तत्र विशिष्टस्यैव अर्थवत्वं समास घटकस्य पूर्व पदस्य उत्तर पदस्य वा अर्थः न वर्तते इति एकः प्रश्नः। द्वितीयः प्रश्नः, अधुना अप्रत्यय घटकं प्रत्यय पदमेव अत्र आवृत्तं। तर्हि अधुना नयतु सकृदेव श्रुतः वर्तते। तर्हि तस्मिन् नयर्थे प्रतियोगिता संबंधेन प्रत्यय पदार्थस्य अन्वयः जातः। तर्हि पुनः इदानीं प्रत्ययान्त तदादि तदादेः प्रतियोगिता संबंधेन अन्वयः भवितुं नार्हति। यदि तदर्थम् अप्रत्यय इति संपूर्णं पदम् आवर्त्यते, तथा सति अप्रत्यय इति पदस्य पूर्वोक्तरीत्या प्रत्यय प्रतियोगिक भेदः अथवा प्रत्यय प्रतियोगिक भेदवत् अयम् अर्थः स्यात्। एवंच प्रत्यय अप्रत्यय पदं प्रत्ययातिरिक्तं प्रत्ययातिरिक्तं सर्वमपि वस्तु बोधयति। तथा च प्रत्यय मात्र वृत्ति विषयता प्रयोजकम् अप्रत्यय पदं न भवति अस्मिन् पक्षे। यतोहि पूर्वमेव अस्माभिः उक्तं यत् प्रत्यय मात्र वृत्ति विषयता प्रयोजकं पदं किं पदं भवति, यत् पदं केवलं प्रत्ययमेव बोधयति, प्रत्ययातिरिक्तं अन्यं धातुं अन्यत् प्रातिपदिकं वा न बोधयति। तत् पदमेव प्रत्यय मात्र वृत्ति विषयता प्रयोजकं पदम् इति कथ्यते। किन्तु यदा अप्रत्यय इति पदस्य आवृत्तिः क्रियते तर्हि तस्य अर्थः प्रत्यय प्रतियोगिक भेदः अथवा प्रत्यय प्रतियोगिक भेदवत् अयम् अर्थः। तर्हि अधुना उभयार्थकत्व पक्षे अप्रत्यय पदं प्रत्ययातिरिक्तमेव बोधयति,
प्रत्ययं नैव बोधयितुं शक्नोति यतोहि भेदस्य प्रतियोगितावच्छेदकेन साकं विरोधः। प्रत्यय प्रतियोगिक भेदीय प्रतियोगितावच्छेदकं प्रत्ययत्वम् एवंच यत्र प्रत्ययत्वं तत्र प्रत्यय प्रतियोगिक भेदः स्थातुं न शक्नोति। प्रत्ययत्वम् अणादिषु वर्तते, स्वादिषु प्रत्ययत्वम् अस्ति, तत्र प्रत्यय प्रतियोगिक भेदः स्थातुं नैव शक्नोति। भेदस्य प्रतियोगितावच्छेदकेन साकं भेदीय प्रतियोगितावच्छेदकेन साकं विरोधात्। एवंच यदा अप्रत्यय इति पदस्य आवृत्तिः क्रियते तदानीम् अप्रत्यय घटकं प्रत्यय पदं कृत्स्नम् अप्रत्यय पदं वा प्रत्यय मात्र वृत्ति विषयता प्रयोजकं न भवति इति कृत्वा अत्र प्रत्यय मात्र वृत्ति विषयता प्रयोजक पद घटिते शास्त्रे तदादेः इत्युपतिष्ठते इत्यर्थिकया। प्रत्यय ग्रहणे यस्मात् स विहितस् तदादेश तदन्तस्य ग्रहणम् इत्यनया परिभाषया तदादेः इत्यंशस्य उपस्थितिः भवितुं नार्हति। तथा सति कथं प्रत्ययान्त तदादि इत्यर्थस्य लाभः संजातः। तर्हि उभयथापि प्रत्यय पदस्य आवृत्ति पक्षे अप्रत्यय पदस्य वा आवृत्ति पक्षे अत्र परिभाषायाः संचारः कर्तुं न शक्यते। तथा च कथं प्रत्ययान्त तदादि इत्यंशस्य लाभः भवति इति प्रश्नः। तत्र उच्यते सत्यम् अत्र प्रत्यय पदस्यैव आवृत्तिः क्रियते। प्रत्यय पदस्य आवृत्ति पक्षेपि द्वौ पक्षौ स्तः। एकः अ इति निषेधार्थकं पृथक् पदम्। अत्र न प्रत्ययः अप्रत्ययः इति समासः न वर्तते, अपितु अ इति निषेधार्थकं भिन्नं पदं, प्रत्यय बोधकं प्रत्यय इति भिन्नं पदं। तदानीम् अस्मिन् सूत्रे पञ्चपदानि सन्ति इति वक्तव्यम्। अधुना यदा अ इति भिन्नं पदमस्ति, प्रत्यय इति भिन्नं पदं वर्तते, समासः नास्ति, तस्मिन् पक्षे एकार्थी भावरूपा शक्तिः अस्ति इति वक्तुं न शक्यते समासवृत्तेः अभावात्। तथा च पार्थक्येन प्रत्यय इति पदम् अथ च अ इति निषेधार्थकं पदम् आवृत्तं भवति। तथा च इदानीम् अर्थवत् अप्रत्ययः अप्रत्ययः अर्थवत् अधातुः अप्रत्ययः अप्रत्ययः प्रातिपदिकम् इति सूत्रस्वरूपं जातम्। इदानीम् अप्रत्यय शब्दे समास वृत्तेः अस्वीकारात् स्वतंत्रं प्रत्यय पदं प्रत्यय मात्र वृत्ति विषयता प्रयोजकं भवति। अतः अत्र प्रत्यय ग्रहणे यस्मात् स विहितस्तदादेश तदन्तस्य ग्रहणम् इत्यनया परिभाषया तदादिः इत्यंशस्य उपस्थितिः जायते। तथा च तदादि विशेष्यक तदंत विधौ प्रत्ययान्त तदादि अयम अर्थः लभ्यते। एवंच पूर्वोच्चरिते निषेधार्थके अशब्दे पूर्वोच्चरितः निषेधार्थकः अशब्दः वर्तते, तस्य भेदार्थकत्वं तस्मिन् भेदे प्रत्ययान्त तदादेः प्रतियोगिता संबंधेन अन्वयः। एवंच प्रत्ययान्त तदादि प्रतियोगिक भेदः अयम अर्थः लभ्यते, प्रत्यय प्रतियोगिक भेदश्च अयम अपि अर्थः लभ्यते। इदा अत्र कल्पे भवतां प्रश्नः स्यात् यत् अ इति निषेधार्थकं पृथक् पदमस्ति इत्यत्र किं प्रमाणम्? तर्हि
अत्र उच्यते धात्वादीनां विशुद्धानां लौकिकार्थो न विद्यते कृत्तद्धितानाम् अर्थश्च केवलानाम् अलौकिकः केवलानां कृत्तद्धितानाम् अलौकिकः अर्थः विद्यते इति उत्तरार्धस्य अर्थः अत्र चिदस्थिमाला टीकायां नागेशभट्टस्य साक्षात् शिष्यः वैद्यनाथ पायगुंडे महोदयः संप्रदाये वैद्यनाथ पायगुंडे महोदयः प्रामाणिकः आचार्यः अधुना अलौकिकः इत्यस्य अर्थः चिदस्थिमाला टीकायां केवलानां कृत्तद्धितानां लौकिकः अर्थः न विद्यते अयम् अर्थः कृतः। तदानीं प्रश्नः तैः उपस्थापितः यत् लौकिकः अर्थः न विद्यते तर्हि अलौकिक इत्यत्र असमर्थ समास कल्पना करणीया भवति। यतोहि सामर्थ्ये सत्येव समासः सामर्थ्यञ्च परस्परान्वयित्वरूपम् ययोः पदयोः समासः चिकीर्षितः तयोः पदार्थयोः परस्परम् अन्वयः स्यात्। अत्र न लौकिकः अलौकिकः नयर्थ भेदे लौकिक पदार्थस्य अन्वयः नास्ति अपितु विद्लि सत्तायां नयर्थ भेदस्य अन्वयः लौकिकः अर्थः न विद्यते नयर्थ भेदस्य सत्तायाम् अन्वयः वर्तते। तर्हि लौकिक पदेन सह समासः अपेक्षितः तर्हि लौकिक पदार्थे एव नयर्थ भेदस्य अन्वयो वक्तव्यः किन्तु नयर्थ भेदः विद्लि सत्तायाम् अन्वेति येन पदेन सह समासः चिकीर्षितः तत्पदार्थे नयर्थ भेदः नैव अन्वेति इति कृत्वा अत्र असमर्थ समासः कल्पनीयः। तस्य समाधानम् उक्तं यत् वस्तुतस्तु अ इति निषेधार्थकं भिन्नं पदम् एवञ्च अलौकिकः इत्यत्र अ इति भिन्नं पदं लौकिकः इति भिन्नं पदम् एवञ्च असमस्त नयः अथवा असमस्त नयर्थस्य क्रियायामेव अन्वयः इति सिद्धान्तः। तर्हि अत्र नयर्थः भेदः सच भेदः प्रकृतस्थले अपदस्य वर्तते अतः नयर्थ भेदार्थकः अशब्दः वर्तते तस्य क्रियायाम् अन्वयः एवञ्च अलौकिक शब्दे अ इति निषेधार्थकं भिन्नं पदं लौकिक इति भिन्नं पदम् इति पदभेदः तैः सिद्धान्तितः। तद्वदेव अत्रापि अप्रत्यय इत्यत्र अ इति निषेधार्थकं भिन्नं पदं प्रत्यय बोधकं प्रत्यय इति भिन्नं पदं वर्तते। अत्र इदं चिदस्थिमाला वचनमेव प्रमाणम्। अथ च अन्यत्र निषेधार्थकः अपदं कुत्र श्रुतं तर्हि उच्यते स्वरादि निपातमव्ययम् इति स्वरादिगणे अशब्दः पठितः वर्तते स निपात संज्ञकः एवञ्च निपतन्ति अनेकेष्वर्थेषु इति निपातः। तर्हि अत्र अशब्दः निषेधार्थकः तत्र असदेव आसीत् इत्यत्र असत् एव आसीत् इति श्रुत्यर्थ निरूपणावसरे आचार्यैः सत् न आसीत् इत्युक्तम्। अत्रापि नयर्थ भेदस्य
असधात्वर्थ क्रियायामेव अन्वयः, न तु सत्पदार्थे अन्वयः। तर्हि यदि असत् इत्यत्र पद विभागः न स्यात्, समासः स्यात्, तर्हि असमर्थ समासस्य छान्दसत्वात् कल्पना करणीया भवति। यदि अशब्दस्य निषेधार्थकत्वम् अंगीक्रियते तथा सति असद् इत्यत्र निषेधार्थकम् अ इति भिन्नं पदं, सद् इति भिन्नं पदं, तथा च तस्य असधात्वर्थ क्रियायाम् अन्वयः भवितुमर्हति इति असदेव आसीत् इति श्रुतिरपि प्रमाणं भवति यत् निषेधार्थकः अशब्दः अस्ति इत्यत्र। एवञ्च चिदस्थिमाला वचन प्रामाण्यात् श्रुत्यर्थ प्रामाण्याच्च अप्रत्यय इत्यत्र अ इति निषेधार्थकं भिन्नं पदम् इति अंगीकार्यम् इति एकः पक्षः। द्वितीयः पक्षः यत् समासस्थले पूर्वपदस्य उत्तरपदस्य वा अर्थवत्वं न भवति इति जहत्स्वार्थवृत्तिपक्षे वक्तव्यम्। तर्हि प्राचीनानान्वये वृत्तित्वावच्छेदेन जहत्स्वार्थवृत्तेः स्वीकारेपि नव्यैः नागेशभट्टैः जहत्स्वार्था तु तत्रैव यत्र रूढी विरोधिनी इति अंगीक्रियते। सर्वत्र जहत्स्वार्था वृत्तिः नैव अंगीक्रियते, अपितु यत्र अवयवार्थस्य समुदायार्थेन रूढ्यर्थेन वा साकं विरोधः भवति तत्रैव जहत्स्वार्था वृत्तिः अंगीक्रियते। यत्र तु अवयवार्थस्य समुदायार्थेन साकं विरोधः नास्ति तत्र जहत्स्वार्था वृत्तिः नैव अंगीक्रियते नव्यैः। यथा अश्वगन्धादि शब्दे अत्र अश्वस्य गन्धः अश्वगन्धः स्त्रीत्व विवक्षायां टापि कृते अश्वगन्धा, अश्वगन्धा शब्देन औषधि विशेषः समुदाय शक्त्या बोध्यते। एवंच औषधि विशेष रूपार्थेन साकं अवयवार्थस्य समास घटक पद पदेन उपस्थापितयोः अर्थयोः विरोधः वर्तते। समास घटकं पदम अश्वपदम गंधापदं च एवंच अश्व संबंधी गंध स्त्रीत्व विशिष्ट गंधः अयम् अवयवार्थः, तेन सह समुदायार्थस्य विरोधः वर्तते इति कृत्वा अत्र जहत्स्वार्था वृत्तिः अंगीक्रियते। किंतु यत्र अवयवार्थस्य समुदायार्थेन साकं विरोधः नास्ति तत्र जहत्स्वार्था वृत्तिः नैव अंगीक्रियते। यथा राजपुरुषः, राजपुरुषः इत्यस्य कः अर्थः? स्वस्वामी भाव संबंधेन राजविशिष्टः पुरुषः। तर्हि समास घटकं यत् पदं वर्तते तस्य राजत्वावच्छिन्न राजा अयम् अर्थः, पुरुषपदस्य पुरुषत्वावच्छिन्न पुरुष अयम् अर्थः, षष्ठ्यर्थः संबंधः। एवंच समास वृत्तेः प्राक् ये अर्थाः भासन्ते ते एव अर्थाः समास वृत्त्यनन्तरं राजपुरुष शब्देन जायमाने बोधेपि भाषन्ते इति कृत्वा अत्र अवयवार्थस्य समुदायार्थेन साकं विरोधः नास्ति। अतः राजपुरुषादिषु जहत्स्वार्था वृत्तिः नैव अंगीक्रियते नव्यैः। एवंच अत्र प्रकृतस्थले
न प्रत्ययः इति असमासदशायां ये अर्थाः भासन्ते इत्युक्ते कः अर्थः भासते तर्हि प्रत्यय प्रतियोगिक भेदः अयम् अर्थः भासते। समासे वै क्रियमाणे अप्रत्यय शब्देन प्रत्यय प्रतियोगिक भेदः अयमेव अर्थः उपस्थाप्यते। एवञ्च समस्तेन अप्रत्यय इति पदेन यः बोधः जातः प्रत्यय प्रतियोगिक भेदः प्रत्यय प्रतियोगिक भेद विषयकः बोधः तादृश बोध विषयी भूतस्य प्रत्यय प्रतियोगिक भेदस्य अवयवार्थेन साकं विरोधः नास्ति। अतः अत्र जहत् स्वार्था वृत्तिः नैव स्वीकर्तुं शक्यते। तथा च समास पक्षेपि अप्रत्यय घटकं प्रत्यय पदम् कृत्स्न प्रत्यय बोधकं भवत्येव। तथा च अप्रत्यय घटक प्रत्यय पदस्य प्रत्यय मात्र वृत्ति विषयता प्रयोजकत्वात् प्रत्यय मात्र वृत्ति विषयता प्रयोजक पदघटिते शास्त्रे तदादिः इत्युपतिष्ठते इत्यर्थिकया। प्रत्यय ग्रहणे यस्मात् स विहितस्तदादेस्तदन्तस्य ग्रहणम् इत्यनया परिभाषया तदादिः इत्यंशस्य उपस्थितिः भवितुम् अर्हत्येव। एवञ्च अस्मिन् कल्पे पार्थक्येन निषेधार्थकस्य नयः अपि आवृत्तिः करणीया भवति। तथा च समास पक्षे पार्थक्येन निषेधार्थकस्य नयः प्रत्यय बोधकस्य प्रत्यय पदस्य च आवृत्तिः भट्टोजि दीक्षितस्य पक्षे च अप्रत्यय शब्दे एकार्थी भाव रूपायाः वृत्तेः सत्वात् तत्र अ इति भिन्नं पदं प्रत्यय इति भिन्नं पदं पूर्वोक्त प्रामाण्यात् इति स्वीकर्तव्यम्। तेन प्रत्ययान्त तदादि प्रतियोगिक भेदः अयम् अर्थः लभ्यते। यद्यपि भगवता पाणिनिना साक्षात् प्रत्ययान्त तदादि पर्युदासः नैव कृतः वर्तते, तथापि तंत्रेण भगवतः पाणिनेः अपि प्रत्ययान्त तदादि पर्युदासः विवक्षित एव वर्तते इति ध्वनयन् दीक्षितः प्रौढमनोरमायां तंत्रादिना उभयं विवक्षितम् इत्यवोचत्। आचार्याणां कृते तंत्रैक शेषौ अस्तः बोध्रीणां तु आवृत्त्यैव बोधः इति हलन्त्यम् इति सूत्रस्य शब्दरत्न ग्रंथे अस्माभिः अवगतं वर्तते। अतः अस्माकं कृते तु आवृत्त्यैव बोधः, आचार्येण तु प्रत्यय पर्युदासः प्रत्ययान्त पर्युदासः तंत्रेण स्वीकृतो वर्तते। अधुना भगवतः पाणिनेः तंत्रेण प्रत्ययान्त पर्युदासोऽपि विवक्षितः अस्ति इति कथं ज्ञायते? प्रत्ययान्त तदादि पर्युदासेऽपि भगवतः पाणिनेः तात्पर्यमस्ति इति कथं ज्ञायते इत्याकांक्षायां दीक्षितैः प्रौढमनोरमायाम् उक्तम्, यदि प्रत्यय एव पर्युदस्येत
तर्हि उत्तरसूत्रे तद्धितान्तस्य संज्ञा विधानं व्यर्थं स्यात् इति दीक्षितैः प्रौढमनोरमायाम् उक्तम्। अयं ग्रन्थः प्रत्ययान्त तदादि पर्युदासे प्रमाण प्रतिपादकः ग्रन्थः वर्तते। तस्य ग्रन्थस्य कः आशयः? तर्हि उच्यते अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति सूत्रे भगवतः पाणिनेः यदि प्रत्यय पर्युदास एव विवक्षितः स्यात्, प्रत्ययान्त तदादि पर्युदासः न विवक्षितः स्यात्, तर्हि कृत्तद्धित समासाश्च इति सूत्रे तद्धितान्तस्य संज्ञा विधानार्थं कृतं तद्धित ग्रहणं व्यर्थं स्यात्। कथम्? अधुना प्रत्ययान्त तदादि पर्युदासः न क्रियते, तथा सति अर्थवद इति सूत्रस्य अर्थः धातु भिन्नं प्रत्यय भिन्नं अर्थवत् शब्द स्वरूपं प्रातिपदिक संज्ञं भवति। अयमेव अर्थः जायते। तथा च उपगोः अपत्यम् औपगवः उपगु ङस् अण् इत्यस्य प्रातिपदिक संज्ञा अपेक्षिता वर्तते। सुपो धातु प्रातिपदिकयोः इति सूत्रस्य प्रवृत्त्यर्थम् उपगु ङस् अण् इत्यवस्थायां यदा उपगु ङस् अण् इति तद्धितान्तस्य प्रातिपदिक संज्ञा भवति, तदा प्रातिपदिकाव्यवः भवति ङस् प्रत्ययः, तस्य सुपो धातु प्रातिपदिकयोः इति सूत्रेण लुग् भवति। एवंच उपगु अण् इति स्थिते गुणे कृते अवादेशे कृते प्रातिपदिक कार्ये कृते आदि वृद्धौ च कृतायाम् औपगवः इति प्रयोगः सिद्ध्यति। इदानीम् उपगु ङस् अण् इत्यस्य प्रातिपदिक संज्ञा विधानार्थं कृत तद्धित समासाश्च इति सूत्रे तद्धित ग्रहणं कृतम्। अधुना तद्धित ग्रहणं मास्तु, अर्थवत् सूत्रेण इव तस्य प्रातिपदिक संज्ञा सेत्स्यति। कथम्? उपगु ङस् अण् अयं समुदायः धातुः न वर्तते, अतः धातु भिन्नः, प्रत्ययः न वर्तते, अतः प्रत्यय भिन्नः, एवंच अर्थवान् अपि अस्ति। तथा च उपगु ङस् अण् इत्यस्य धातु भिन्नत्वात् प्रत्यय भिन्नत्वात् प्रत्यय अर्थवत् शब्द स्वरूपत्वाच्च अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति सूत्रेणैव सिद्धायां प्रातिपदिक संज्ञायां तस्य प्रातिपदिक संज्ञा विधानार्थं कृत्तद्धित समासाश्च इति सूत्रे कृतं तद्धित ग्रहणं व्यर्थं भवति। तदेव व्यर्थी भूय ज्ञापयति यत् अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति सूत्रे भगवतः पाणिनेः प्रत्ययान्त तदादि पर्युदासः अपि विवक्षितो वर्तते। तस्य लाभश्च अस्माभिः आवृत्त्या करणीयः। कथं लाभः भवति इति अस्माभिः आलोचितमेव। यदा प्रत्ययान्त तदादि पर्युदासः क्रियते तदा अर्थवद इति सूत्रेण उपगु ङस् अण् इत्यस्य प्रातिपदिक संज्ञा न सिद्धा वर्तते। यतोहि उपगु ङस् अण् अयं समुदायः यद्यपि धातु भिन्नः प्रत्यय भिन्नः किन्तु प्रत्ययान्त तदादि भिन्नः नास्ति। अयं समुदायः प्रत्ययान्त तदादिरेव वर्तते, प्रत्ययान्त तदादि भिन्नः नास्ति। अतः अत्र उपगु ङस् अण् इति समुदाये
प्रत्ययान्त तदादि प्रतियोगिक भेदस्य असत्वात् अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति सूत्रेण प्रातिपदिक संज्ञा न सिद्धा, अतः तस्य प्रातिपदिक संज्ञा विधानार्थं कृत्तद्धित समासाश्च इति सूत्रे तद्धित ग्रहणं सार्थकं भवति। अतः तद्धित ग्रहणमेव प्रत्ययान्त तदादि पर्युदासे प्रमाणं वर्तते इति श्रीमतां दीक्षितानाम् आशयः। कृत ग्रहणं तु प्रत्ययान्त तदादि पर्युदासे प्रमाणं भवितुं नार्हति, यतोहि पाचकः इत्यत्र यद्यपि कृतग्रहणाभावेपि अर्थवत् इति सूत्रेण प्रातिपदिक संज्ञा साधयितुं शक्यते, तथापि लीह दूह इत्यादि क्विवन्तानाम् अर्थवत् सूत्रेण प्रातिपदिक संज्ञा साधयितुं न शक्यते, यतोहि लीह इति क्विप् प्रत्ययान्तः शब्दः तस्य प्रातिपदिक संज्ञा अपेक्षिता वर्तते स्वाद्युत्पत्त्यर्थं। तथा च अर्थवत् सूत्रे धातु पर्युदाशः वर्तते, तेन धातु भिन्नस्यैव प्रातिपदिक संज्ञा विधीयते। तथा च किवन्ताः विजन्ताः धातुत्वं न जहति इति नियमात् किप् प्रत्यये क्विप् प्रत्यये कृतेपि लिह इत्यत्र धातुत्वम् अस्त्येव, अतः लिह इति शब्दः धातु भिन्नः न वर्तते। तस्मात् प्रत्ययान्त तदादि पर्युदासा भावेपि अर्थवत् सूत्रेण तस्य प्रातिपदिक संज्ञा भवितुं नार्हति, अतः तस्य प्रातिपदिक संज्ञा संपादनार्थं कृत तद्धित इति सूत्रे कृत ग्रहणम् आवश्यकमेव अस्ति। अतः कृत ग्रहणं प्रत्ययान्त तदादि पर्युदासे न प्रमाणम् अपितु तद्धित ग्रहणमेव प्रमाणम् इति मनोरमाकाराणां श्रीमतां भट्टोजि दीक्षितानाम् आशयः। इतः परम् अस्माभिः आलोचनीयम् अस्ति यत् तद्धित ग्रहणं प्रत्ययान्त पर्युदासे प्रमाणम् अथवा प्रत्ययान्त तदादि पर्युदासे प्रमाणम् इति अस्माभिः आलोचनीयम् अस्ति। अधुना प्रत्ययान्त पर्युदासे प्रत्ययान्त तदादि पर्युदासे वा कः भेदः, कुत्र च लाघवम् इति आलोचनीयम्। तत्र प्रत्ययान्त तदादि पर्युदासः न क्रियते, केवलं प्रत्ययान्त पर्युदास एव क्रियताम्, प्रत्ययान्त भिन्नम् अयमेव अर्थः स्वीक्रियताम्। अधुना अस्य अर्थस्य कथं सिद्धि? तर्हि अस्माभिः प्रतिपादितं यत् धातु प्रतियोगिक भेदः स्वरूप संबंधेन शब्द स्वरूपे विशेषणं, प्रत्यय प्रतियोगिक भेदः स्वरूप संबंधेन शब्द स्वरूपे विशेषणं, अर्थवत्वमपि स्वरूप संबंधेन शब्द स्वरूपे विशेषणं। तर्हि अत्र प्रत्यय पदार्थः अपि विशेषणं भवितुमर्हति। तर्हि विशेषणत्वादेव शब्दस्वरूपं विशेष्यमादाय प्रत्यय इति विशेषणमादाय येन विधिस्तदन्तस्य इति सूत्रेण तदन्त विधिः अस्तु। तथा च प्रत्ययान्त अयमर्थः लप्स्यते। तत्र प्रत्ययान्त पदार्थस्य नयर्थ भेदे प्रतियोगिता संबंधेन अन्वये प्रत्ययान्त प्रतियोगिक भेदः अयम् अर्थः लप्स्यते। अस्मिन् कल्पे
प्रत्यय ग्रहणे यस्मात् स विहितस्तदादेस्तदन्तस्य ग्रहणम् अस्याः परिभाषायाः उपस्थितिः न करणीया भवति इति प्रक्रिया लाघवम्। केवलं परिभाषायाः उपस्थितिः न करणीया भवति, शब्दस्वरूपं विशेष्यमादाय येन विधिस्तदन्तस्य इति सूत्रेणैव तदन्त विधौ प्रत्ययान्त परिउदासः लब्धुं शक्यते। तथा इदानीं तद्धित ग्रहणस्यापि वैयर्थ्यं न भवति, यतोहि उपगु ङस् अण् अयं समुदायः प्रत्ययान्त एव वर्तते, प्रत्ययान्त भिन्नः नास्ति। कथं? प्रत्ययान्त इत्यस्य कः अर्थः? प्रत्ययनिष्ठ चर्मावयवता निरूपकः समुदायः प्रत्ययान्तः इति कथ्यते। अर्थात यस्य शब्दस्य अन्तावयवः प्रत्ययः भवति स शब्दः प्रत्ययान्तः इति कथ्यते। उपगु ङस् अण् अस्य शब्दस्य अन्तावयवः अण् वर्तते, स च प्रत्ययः एवञ्च प्रत्ययः अण् तन्निष्ठ अन्तावयवता निरूपकः समुदायः उपगु ङस् अण् अयं समुदायः भवति। अतः अयं समुदायः प्रत्ययान्त एव, प्रत्ययान्त भिन्नः नास्ति इति कृत्वा पूर्वसूत्रेण उपगु ङस् अण् इत्यस्य प्रातिपदिक संज्ञा न प्राप्ता। तस्य प्रातिपदिक संज्ञा विधानार्थम् उत्तर सूत्रे तद्धित ग्रहणम् आवश्यकम्। तर्हि इदानीं द्विधा स्थिति समागता। तद्धित ग्रहणं प्रत्ययान्त पर्युदासे प्रमाणम् आहोस्वित प्रत्ययान्त तदादि पर्युदासे प्रमाणम्। अत्र भवतां जिज्ञासा स्यात्, उभयोः कः विशेषः? प्रत्ययान्त तदादि पर्युदासः क्रियते तदा कः विशेषः? प्रत्ययान्त पर्युदासः क्रियते तदा कः विशेषः? तर्हि उच्यते यदा प्रत्ययान्त तदादि पर्युदासः क्रियते। इदं ध्यातव्यं, प्रत्ययान्त तदादि पर्युदासः इत्युक्ते प्रत्यय ग्रहणे यस्मात् स विहितस्तदादेस्तदन्तस्य ग्रहणम् इत्यनया परिभाषया तदादि इत्यंशम् उपस्थाप्य यदा तदादि विशेष्यक तदन्त विधिः क्रियते तदा प्रत्ययान्त तदादि अयम् अर्थः लभ्यते। तस्य प्रतियोगिता संबंधेन भेदेन अर्थ भेदे अन्वयः तदा प्रत्ययान्त तदादि प्रतियोगिक भेदः अयम् अर्थः लभ्यते। इदं मनसि धारणीयम्। तथा च यदा प्रत्ययान्त तदादि पर्युदासः क्रियते तदा समास ग्रहणस्य नियमार्थत्वं भवति। यदा प्रत्ययान्त पर्युदासः क्रियते तदा समास ग्रहणस्य विध्यर्थत्वम्। एकवारं प्रतिपादयामि कथं नियमार्थत्वं भवति, कथं विध्यर्थत्वं। तदनन्तरं अधुना प्रत्ययान्त तदादि पर्युदासः करणीयः, प्रत्ययान्त पर्युदासो वा करणीयः इति विचारयिष्यते। अधुना प्रत्ययान्त पर्युदास एव क्रियते, तर्हि समास ग्रहणं विध्यर्थं भवति, नियमार्थं न भवति। पूर्वं नियमार्थं कथं भवति स्म? तर्हि सिद्धांत कौमुद्यां लघु शब्देन्दु शेखरादिषु च भवद्भिः पठितं स्यात्, अवगतं स्यात् यत् राजन् ङस् पुरुषु इत्यस्य प्रातिपदिक संज्ञा विधानार्थं कृत्तद्धित समासाश्च इति सूत्रे समास ग्रहणं कृतं वर्तते। किन्तु राजन् ङस् पुरुषु अयं समुदायः धातु भिन्नः, प्रत्यय भिन्नः, प्रत्ययान्त तदादि भिन्नः। प्रत्ययान्त तदादि भिन्नः कथमस्ति? यतोहि प्रत्ययान्त तदादिः इत्युक्ते यस्य
समुदायस्य अन्तावयवः प्रत्ययः आद्यावयवः प्रत्ययस्य प्रकृतिश्च भवति स समुदायः प्रत्ययान्त तदादि समुदायः कथ्यते। यथा रामसु अयं समुदायः वर्तते, अस्य समुदायस्य अन्तावयवः अस्ति सुप्रत्ययः, तस्य प्रकृतिः वर्तते राम इति, स च अस्य समुदायस्य आद्यावयवः। तर्हि यस्मात् प्रत्ययः विहितः स आद्यावयवः अथ च प्रत्ययः अन्तावयवः यस्य समुदायस्य भवति स समुदायः प्रत्ययान्त तदादि समुदायः इति कथ्यते। यथा रामसु राजनङस् पुरुषसु अयं समुदायः प्रत्ययान्त तदादि न वर्तते, यतोहि सुप्रत्ययः कस्मात् विहितः? पुरुष शब्दात् विहितः। तर्हि सुप्रत्ययः राजनङस् पुरुषसु इति समुदायस्य अन्ते तु अस्ति, किन्तु सुप्रत्ययस्य प्रकृतिः पुरुष शब्दः। राजनङस् पुरुषसु इति समुदायस्य आद्यावयवः न वर्तते। पुरुषसु अयं समुदायः यद्यपि प्रत्ययान्त तदादि समुदायः, प्रत्ययान्त तदादिः वर्तते, राजनङस् पुरुषसु इति प्रत्ययान्त तदादिः, राजनङस् पुरुषसु अयं समुदायः प्रत्ययान्त तदादि समुदायः, प्रत्ययान्त तदाद्योः समुदायः। अत्र द्वौ प्रत्ययान्त तदादि सह राजनङस् इति एकः प्रत्ययान्त तदादिः, पुरुषसु इति अपरः प्रत्ययान्त तदादिः। किन्तु राजनङस् पुरुषसु अयं समुदायः प्रत्ययान्त तदादिः न वर्तते, यतोहि तस्य आद्य अवयवः राजन् शब्दः वर्तते। राजन् शब्दात् विहितः ङस् प्रत्ययः अस्य समुदायस्य अन्तावयवो न भवति। यः अन्तावयवः सुप्रत्ययः स राजन् शब्दात् न विहितः इति कृत्वा राजनङस् पुरुषसु अयं समुदायः प्रत्ययान्त तदादि समुदायः न भवति। एतावता प्रत्ययान्त तदादेः कश्चन परिष्कारः सिद्ध्यति, प्रत्यय विशिष्टत्वं प्रत्ययान्त तदादित्वं। वैशिष्ट्यञ्च स्वघटितत्व स्वनिष्ठ विधेयता निरूपित उद्देश्यताश्रय घटितत्व, स्वेतरा घटितत्व, स्वनिष्ठ विधेयता निरूपित उद्देश्यताश्रयेतरा घटितत्व। एतत् संबंध चतुष्टयेन एकत्र समन्वयं कुर्मः। रामसु अत्र प्रत्ययः वर्तते सुप्रत्ययः, तद् विशिष्टः समुदायः भवति रामसु इति समुदायः। कथं? स्वघटितत्व, स्वं प्रत्ययः सुप्रत्ययः, तद् घटितत्वं, घटितत्वम् इत्युक्ते तत् मिलितत्वम् अस्ति रामसु इति समुदाये। एवंच स्वनिष्ठ विधेयता निरूपित उद्देश्यताश्रये घटितत्व, स्वं सुप्रत्ययः, तन्निष्ठ विधेयता निरूपित उद्देश्यता राम शब्दे, उद्देश्यताश्रयः राम शब्दः, तद् घटितत्वमपि रामसु इत्यत्र अस्ति। एवंच स्वेतरा घटितत्वं, स्वं सुप्रत्ययः, तद् इतरः घटपटादि, तद् अघटितत्वम् अस्ति रामसु इति समुदाये। स्वनिष्ठ विधेयता निरूपित उद्देश्यताश्रयेतरा घटितत्वं, स्वं सुप्रत्ययः, तन्निष्ठ विधेयता निरूपित उद्देश्यताश्रयः राम शब्दः, तदितर हरि शब्दः, तद् अघटितत्वमपि अस्ति। अतः रामसु अयं समुदायः सुप्रत्यय विशिष्टः, स्वघटितत्व, स्वनिष्ठ विधेयता निरूपित उद्देश्यताश्रय घटितत्व, स्वेतरा घटितत्व, स्वनिष्ठ विधेयता निरूपित उद्देश्यताश्रयेतरा घटितत्व। एतत् संबंध चतुष्टयेन भवति। परं राजनङस् पुरुषसु इत्यत्र अयं समुदायः, राजनङस् पुरुषसु अयं समुदायः प्रत्यय विशिष्टो न भवति। अधुना प्रत्यय शब्देन द्वयोः ग्रहणम् अत्र कर्तुं शक्यते, ङस् प्रत्ययस्य सुप्रत्ययस्य च। अत्र प्रथमं ङस् प्रत्ययः गृह्यते, तथा च
स्वं ङस् प्रत्ययः तद् घटितत्वम् अस्ति। एवञ्च स्वनिष्ठ स्वं ङस् प्रत्ययः तन्निष्ठ विधेयता निरूपित उद्देश्यताश्रयः राजन शब्दः तद् घटितत्वमपि अस्ति। एवञ्च स्वेतर ङस् प्रत्ययेतर सुप्रत्ययः तद् घटितत्वमेव अस्ति। राजन् ङस् पुरुषु इति समुदाये अघटितत्वं नास्ति। एवञ्च तृतीयः सम्बन्धः चतुर्थः सम्बन्धः भवति स्वनिष्ठ विधेयता निरूपित उद्देश्यताश्रय इतर अघटितत्व। तर्हि स्वं ङस् प्रत्ययः तन्निष्ठ विधेयता निरूपित उद्देश्यताश्रयः राजन शब्दः तदितर पुरुष शब्दः तद् घटितत्वम् एव अस्ति। एवञ्च राजन् ङस् पुरुषु इत्यत्र तृतीय चतुर्थ सम्बन्धयोः अभावात् प्रत्यय विशिष्टः अयं राजन् ङस् पुरुषु अयं समुदायः न भवति। यदि प्रत्यय शब्देन सुप्रत्ययः गृह्यते तथा सति स्वं सुप्रत्ययः तद्घटितत्वम् अस्ति। सुप्रत्यय निष्ठ उद्देश्यता निरूपित सुप्रत्यय निष्ठ विधेयता निरूपित उद्देश्यताश्रयः पुरुष शब्दः तद्घटितत्वमपि अस्ति। किन्तु स्वेतर भवति राजन शब्दः तद् अघटितत्वं न वर्तते इति कृत्वा तृतीयः सम्बन्धः न गतः। चतुर्थः सम्बन्धः स्वनिष्ठ विधेयता निरूपित उद्देश्यताश्रय इतर अघटितत्वम्। तर्हि स्वं सुप्रत्ययः तन्निष्ठ विधेयता निरूपित उद्देश्यताश्रय पुरुषेतर भवति राजन शब्दः तद् घटितत्वमेव अस्ति, अघटितत्वं न वर्तते इति कृत्वा राजन् ङस् पुरुषु अयं समुदायः प्रत्ययान्त तदादि समुदायः न भवति। तस्मात् प्रत्ययान्त तदादि भिन्नः अयं समुदायः एवञ्च अर्थवान् अपि वर्तते। अतः धातु भिन्नत्वात् प्रत्यय भिन्नत्वात् प्रत्ययान्त तदादि भिन्नत्वात् अर्थवत् शब्द स्वरूपत्वाच्च अर्थवद धातुर प्रत्ययः प्रातिपदिकमिति सूत्रेणैव प्रातिपदिक संज्ञा सिद्धा। तस्यैव प्रातिपदिक संज्ञा विधानार्थं कृत तद्धित समासाश्च इति सूत्रे कृतं समास ग्रहणं नियमार्थं भवति। सिद्धे सति आरभमाणो विधिः नियमाय कल्प्यते। एवञ्च यदा प्रत्ययान्त तदादि पर्युदासः क्रियते तदा अस्माभिः किं दृष्टं समास ग्रहणं नियमार्थं भवति। यदा प्रत्ययान्त पर्युदासः एव क्रियते तदा समास ग्रहणं तु नियमार्थं न भवति। कथं? प्रत्ययान्त पर्युदासः इत्यस्य कः अर्थः? प्रत्ययान्त भिन्नः। प्रत्ययान्त इत्यस्य अर्थः प्रत्ययनिष्ठ चर्मावयवता निरूपकः समुदायः। तर्हि राजन् ङस् पुरुषु अयं समुदायः प्रत्ययान्त एव वर्तते। यतोहि प्रत्ययः सुप्रत्ययः तन्निष्ठ चर्मावयवता निरूपकः समुदायः राजन् ङस् पुरुषु अयं समुदायः। प्रत्ययान्त इत्यस्य अर्थः भवद्भिः अवगतः एव अस्ति। यस्य समुदायस्य अन्तावयवः प्रत्ययः भवति स समुदायः प्रत्ययान्त इति। तर्हि अत्र अयं राजन् ङस् पुरुषु अयं समुदायः प्रत्ययान्त एव भवति, प्रत्ययान्त भिन्नः न भवति इति कृत्वा अर्थवत् इति सूत्रेण तस्य प्रातिपदिक संज्ञा न सिद्धा। तस्मात् समासस्य प्रातिपदिक संज्ञा विधानार्थं कृत तद्धित समासाश्च इति सूत्रे समास ग्रहणं विध्यर्थमेव अस्ति। एवञ्च प्रत्ययान्त तदादि पर्युदासे समास ग्रहणस्य नियमार्थत्वं, प्रत्ययान्त मात्र पर्युदासे समास ग्रहणस्य विध्यर्थत्वम् इति विशेषः वर्तते। अधुना वैयाकरणैः किं वक्तव्यं? यतः भाष्यकारैः समास ग्रहणस्य नियमार्थत्वमेव स्वीकृतं वर्तते, तस्मात् प्रत्ययान्त भिन्नम् इत्यनेन प्रत्ययान्त तदादि भिन्नम् अयमेव अर्थः भट्टोजि दीक्षितस्य अस्माकं वा विवक्षितः वर्तते इति सिद्धान्तः। किन्तु इदानीं कृतद्धित समासाश्च इति सूत्रं प्रत्ययान्त पर्युदासे अपि प्रमाणं भवितुमर्हति, प्रत्ययान्त तदादि पर्युदासे अपि प्रमाणं भवितुमर्हति। यदा प्रत्ययान्त पर्युदासः क्रियते तदा लाघवम्
अस्ति प्रत्यय ग्रहणे यस्मात् सविहितस्तदादेस्तदन्तस्य ग्रहणम् अनया परिभाषया तदाद्यंसस्य उपस्थितिः न करणीया भवति। तस्मात् अत्र प्रत्ययान्त पर्युदास एव भवतु, तत्रापि भगवतः पाणिनेः तात्पर्यम् अवगन्तुं शक्यते। तर्हि प्रत्ययान्त तदादि पर्युदासे किं प्रमाणम् इति अस्माभिः विचारणीयं वर्तते। अधुना समासग्रहणस्य नियमार्थत्वं भाष्यकारैः उक्तं। तर्हि झटिति अस्माभिः वक्तुं शक्यते यत् समासग्रहणस्य नियमार्थत्वं भगवता भाष्यकारैः उक्तं वर्तते। तस्मात् भाष्य प्रामाण्यादेव प्रत्ययान्त तदादि पर्युदास एव अस्तु। प्रत्ययान्त पर्युदास अस्माभिः प्रक्रिया लाघवे अपि प्रत्ययान्त पर्युदासः न स्वीक्रियते। तर्हि पुनः तत्र प्रश्नः स्यात् भाष्यकारैरेव प्रत्ययान्त पर्युदासः किमर्थं नाङ्गीकृतः, समासग्रहणस्य विध्यर्थत्वमेव कुतो नाङ्गीकृतम् भाष्यकारैरेव। यतोहि यदा कस्यचित् विधेः नियमार्थत्वं विध्यर्थत्वम् एतद् उभयमपि संभवति तदा विधि नियम संभवे विधिरेव ज्यायान्। यदा विध्यर्थत्वमपि संभवति नियमार्थत्वमपि संभवति तदा भाष्यकारैः तस्य विधेः विध्यर्थत्वमेव अंगीकृतं वर्तते, नियमार्थत्वम् अंगी न कृतं वर्तते। अतः इति एकः हेतुः विध्यर्थत्व स्वीकारे। द्वितीयः हेतुः यत् कृत्तद्धित समासाश्च इति सूत्रे समासग्रहणं कृतं वर्तते। यदा प्रत्यय ग्रहणे यस्मात् सविहितस्तदादेस्तदन्तस्य ग्रहणम् अनया परिभाषया तदाद्यंसस्य उपस्थितिः भवति तदा समासग्रहणं कृत्तद्धित समासाश्च इति सूत्रे व्यर्थं भवति। तर्हि परिभाषायाः उपस्थिति दशायां प्रधानस्य बाधः कल्पनीयः भवति। प्रधानम् इत्युक्ते भगवता पाणिनिना यत् सूत्रं विरचितं तत् प्रधानं। परिभाषा ज्ञापक न्याय सिद्धा वर्तते, साक्षात् कंठरवेण भगवता पाणिनिना नोक्ता वर्तते, अतः परिभाषा अप्रधाना। तर्हि अधुना यदि परिभाषायाः उपस्थितिः अंगीक्रियते तर्हि प्रधानस्य समासस्य वैयर्थ्यं भवति। तर्हि समासग्रहणात् अप्रधानायाः परिभाषायाः एव बाधः कल्पनीयः। समासग्रहणात् अर्थवत् धातुर प्रत्ययः प्रातिपदिकम् इति सूत्रे प्रत्यय ग्रहणे यस्मात् सविहितस्तदादेस्तदन्तस्य ग्रहणम् इयं परिभाषा न प्रवर्तते इति कल्प्यताम्। यत्र प्रधानस्य बाधः अप्रधानस्य बाधो वा तत्र अप्रधानस्यैव बाधः अंगीकार्यः न तु प्रधानस्य। तर्हि कृत्तद्धित समासाश्च इति सूत्रे यतः भगवता पाणिनिना समासग्रहणं कृतं तेन ज्ञायते यत् अर्थवत् सूत्रे प्रत्यय ग्रहणे यस्मात् सविहितस्तदादेस्तदन्तस्य ग्रहणम् अस्याः परिभाषायाः प्रवृत्तिः न भवति। तर्हि समासग्रहणमेव परिभाषा प्रवृत्तौ प्रतिबंधकं भविष्यति। अन्यथा यदा प्रत्यय पदस्य आवृत्तिः क्रियते तदानीमपि प्रत्यय पदं प्रत्यय मात्र वृत्ति विषयता प्रयोजकं तु अस्ति एव। तर्हि परिभाषा प्रवृत्तौ किं प्रतिबंधकम् इति प्रश्नः स्यादेव। अधुना शब्दस्वरूपं विशेष्यमादाय तदन्त विधि अस्तु,
तत्र न विप्रतिपत्तिः। किन्तु तदानीं यदा प्रत्यय पदस्य आवृत्तिः क्रियते तदानीमपि आवृत्तं प्रत्यय पदं प्रत्यय मात्र वृत्ति विषयता प्रयोजकम् अस्त्येव। तर्हि परिभाषायाः यल्लिङ्गं प्रत्यय मात्र वृत्ति विषयता प्रयोजकं पदं तल्लिङ्गं तु अत्र अस्त्येव। तर्हि परिभाषायाः प्रवृत्तौ किं प्रतिबन्धकम् इति प्रश्नः स्यादेव। तर्हि प्रतिबन्धकम् अत्र अस्ति कृत्तद्धित समासाश्च इति सूत्रे समासग्रहणमेव इति पूर्वपक्षी वदेत्। यतोहि परिभाषायाः यदा प्रवृत्तिः भवति तदा प्रत्ययान्त तदादिपरि उदासः अयम् अर्थः लभ्यते। तथा च कृत्तद्धित समासाश्च इति सूत्रे समासग्रहणं व्यर्थं भवति। तर्हि अतः समासग्रहणमेव परिभाषायाः प्रवृत्तौ प्रतिबन्धकं भविष्यति। तथा च अत्र परिभाषा न प्रवर्तनीया इति द्वितीयः हेतुः। तृतीयः हेतुः वर्तते यत् राजनङस् पुरुषु अयं समुदायः प्रत्ययान्त तदादेः तदाद्योः समुदायः। अत्र द्वौ प्रत्ययान्त तदादी स्तः। राजनङस् इति एकः प्रत्ययान्त तदादिः, द्वितीयः पुरुषु इति प्रत्ययान्त तदादिः। एवञ्च चणक समुदायो चणको न, चणक समुदायः चणको न इति भेदः नैव अंगीक्रियते। अर्थात व्यासज्य वृत्ति धर्मावच्छिन्नानि योगिताक प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताक भेदः नैयायिकैः नैव अंगीक्रियते। अतएव चणक समुदायो चणको न इति वाक्यस्य न प्रामाण्यम्। यदि व्यासज्य वृत्ति धर्मावच्छिन्नानि योगिताक प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताक भेदः अंगीक्रियेत तथा सति चणक समुदायेपि चणक प्रतियोगिक भेदस्य अवगाहनात् चणक समुदायो चणको न इति वाक्यस्य प्रामाण्यं स्यादेव। किन्तु चणक समुदायो चणको न, घट समुदायो घटो न, धान्य राशि धान्यं न इति भेदः नैव धर्तुं शक्यते। यत्र पंचघटाः वर्तन्ते तत्र घटो न इति भेदः धर्तुं न शक्यते। अतः चणक समुदायो चणको न, घट समुदायो घटो न इति वाक्यस्य प्रामाण्यापत्तिवारणाय व्यासज्य वृत्ति धर्मावच्छिन्नानि योगिताक प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताक भेदः नैव अंगीक्रियते। अत्रापि प्रत्ययान्त तदादि समुदाये यदि प्रत्ययान्त तदादि प्रतियोगिक भेदः अंगीक्रियते तर्हि यत्र भेदः भवति स भेदस्य अनियोगी। एवञ्च प्रत्ययान्त तदादि समुदाये प्रत्ययान्त तदादि प्रतियोगिक भेदः अंगीक्रियते तर्हि भेदस्य प्रतियोगी भवति प्रत्ययान्त तदादि, भेदस्य अनियोगी भवति प्रत्ययान्त तदादि समुदायः। अत्र द्वयोः समुदायः वर्तते इति कृत्वा अनियोगितावच्छेदको धर्मः द्वित्वं भवति। तर्हि द्वित्वं व्यासज्य वृत्ति धर्मः। तर्हि यदि प्रत्ययान्त तदादि समुदाये प्रत्ययान्त तदादि प्रतियोगिक भेदः उच्यते तर्हि अयं भेदः व्यासज्य वृत्ति धर्मावच्छिन्नानि योगिताक प्रत्येक वृत्ति धर्मावच्छिन्न प्रतियोगिताक भेदो भवति। सच भेदः नैव अंगीक्रियते अन्यथा चणक समुदायो चणको न इति वाक्यस्यापि प्रामाण्यं स्यात्। तथा च प्रत्ययान्त तदादि पर्युदास पक्षेपि राजनङस् पुरुषु इत्यत्र प्रत्ययान्त तदादि प्रतियोगिक भेदस्य असत्वात् समास ग्रहणस्य विध्यर्थत्वमेव उचितं न तु नियमार्थत्वम्। अतः अस्मादपि हेतोः प्रत्यय ग्रहणे यस्मात् सविहितस्तदादेस्तदन्तस्य ग्रहणम् अस्याः परिभाषायाः अर्थवत् सूत्रे उपस्थितिः नैव कार्या इति त्रिभिः हेतुभिः समास ग्रहणस्य विध्यर्थत्वमेव अस्तु। अर्थात्
अर्थवत् सूत्रे प्रत्ययान्त पर्युदास एव अस्तु, प्रत्ययान्त तदादि पर्युदासः मास्तु, प्रत्ययान्त मात्र पर्युदासेऽपि कृत तद्धित समासाश्चैति सूत्रे तद्धित ग्रहणम् आवश्यकं भवत्येव। अतः तद्धित ग्रहणं प्रत्ययान्त पर्युदासे एव प्रमाणं भवतु, प्रत्ययान्त तदादि पर्युदासे प्रमाणं किमर्थम् इति प्रश्नः स्यात्। तर्हि अधुना प्रत्ययान्त तदादि पर्युदासः किमर्थम् अंगीकार्यः, तस्य किं प्रयोजनम्? अधुना समासग्रहणस्य नियमार्थत्वम् अस्ति इति कृत्वा भाष्यकारैः प्रत्ययान्त तदादि पर्युदास एव अंगीकृतः इति वक्तुं न शक्यते। यतोहि अधुना भाष्यकाराणाम् उपरि एव आशंका वर्तते। भाष्यकारैः एव त्रिभिः हेतुभिः समासग्रहणस्य विध्यर्थत्वं कुतो नाङ्गीकृतम् इति पूर्वपक्षी तत्रैव आक्षेपं करोति। तर्हि अधुना समासग्रहणस्य किंचित् अन्यत् प्रत्ययान्त तदादि पर्युदासस्य किंचित् अन्यत् प्रयोजनं वक्तव्यम्। यदा प्रयोजनं सिद्धं तदा प्रत्ययान्त तदादि पर्युदासम् अंतरेण तत् प्रयोजनं प्रत्ययान्त मात्र पर्युदासे साधयितुं न शक्यते। यदा प्रत्ययान्त तदादि पर्युदासः आवश्यकः तदा कथंचिदपि समासग्रहणस्य विध्यर्थत्वं वक्तुं न शक्यते, अपितु नियमार्थत्वमेव अस्ति इति अस्माभिः वक्तुं शक्यते। अतः समासग्रहण प्रत्ययान्त तदादि पर्युदासस्य किमस्ति प्रयोजनम् इति तावत् निरूपणीयम्। इदानीं कालः समाप्तः। अतः ये जिज्ञासवः सन्ति, अत्र विद्वांसः उपस्थिताः वर्तन्ते, ते प्रार्थ्यन्ते यत् अद्य काचित् जिज्ञासा अस्ति चेत् कृपया वदन्तु। मया अधिकः कालः नीतः, तदर्थम् अहं क्षन्तव्यः। तंत्रपदस्य अर्थः सकृदुच्चरितत्वे सति अनेकार्थबोधकत्वम्। यदा अत्र प्रकृतस्थले अप्रत्यय इति पदं सकृद उच्चरितं, किन्तु तस्य द्वौ अर्थौ स्तः। प्रत्यय प्रतियोगिक भेदः, प्रत्ययान्त तदादि प्रतियोगिक भेदः। एवञ्च सकृद उच्चरितत्वे सति अनेकार्थबोधकत्वं तन्त्रत्वम्। अन्यः कश्चन प्रश्नः? अनम्यूट कृत्वापि भवन्तः वक्तुं शक्नुवन्ति। कदाचित् लेखने विलम्बः स्यात्, अतः अनम्यूट कृत्वापि वक्तुं शक्नुवन्ति। एवं क्वचित् उच्यते तन्त्रेण द्विधा उच्यते, तन्त्रेण द्विधा उच्यते। तर्हि एवं तन्त्रेण इति कथम् उपयुज्यते सर्वत्र? तन्त्रेण द्विधा उच्यते इति। भवतां ध्वनिः सम्यक् न श्रूयते। उत्तम महोदयः। आं महोदय। एवं क्वचित् उच्यते एवं आवृत्त्या द्विधा कथनं, तत्र एवं सर्वत्र तन्त्रेण द्विधा आवृत्तिः, तन्त्रेण द्विधा आवृत्तिः इति उच्यते। तत्र सर्वत्र तन्त्रपदस्य कथम् उपयोगः? एवं वक्तुं शक्यते यत् अस्य पदस्य एवं आवृत्त्या द्विधा प्रयोगः। आवृत्तिः अस्माकं कृते आवृत्तिः बोद्धुस्तु आवृत्त्यैव बोधः। आचार्याणां कृते तन्त्रैकशेषौ स्तः। यत्र अनेकार्थबोधकत्वं कस्यचित् पदस्य आचार्याणाम् अभिप्रेतं वर्तते, तत्र आचार्यैः तन्त्रेण निर्देशः क्रियते। किन्तु अस्माकं तन्त्रेण अनेकार्थबोधकत्वं न भवति। अस्माकं कृते तन्त्रं न वर्तते, अस्माकं तु आवृत्त्यैव बोधः। अतः यत्र आचार्यैः तन्त्रेण निर्देशः कृतः वर्तते, तादृशस्थले अस्माभिः बोद्धिभिः आवृत्त्या बोधः अंगीकरणीयः। कथम्? अधुना आचार्यः कथं
लक्षणं करोति तर्हि स्वयोग दृष्ट्या सर्वाणि लक्ष्याणि पश्यति, तदनन्तरं किंचित लक्षणं करोति। किंतु अस्माकं परिमितमतीनां सर्वेषां लक्ष्याणां ज्ञानं न संभवति। अतः अस्माभिः कानिचित् लक्ष्याणि ज्ञात्वा तत्सादृश्येन अन्यान्यपि लक्ष्याणि संभाव्य लक्षणं क्रियते। अतएव अस्माभिः कृते लक्षणे दोष संभावना, दोष संदेहः भवति। किंतु सर्वज्ञानां महर्षिणां लक्षणे दोष संभावना कस्यचित् पदस्य अनर्थक्यं वा न भवति। तर्हि आचार्यः पश्यति यत् अप्रत्यय पदस्य अत्र द्विधा अर्थः विवक्षितः। स च अर्थः कथं वक्तव्यः? तर्हि तंत्रेण, तंत्रे इत्युक्ते सकृदुच्चरितत्वे सति अनेकार्थबोधकत्वम्। अस्माकं तु सकृदुच्चरितेन पदेन अनेकार्थ विषयक बोधः न संभवति। सकृदुच्चरितः शब्दः सकृदेव अर्थं गमयति, न तु बारंबारं। तर्हि सकृदुच्चरितेन अप्रत्यय इति पदेन अस्माकं सकृदेव प्रत्यय प्रतियोगिक भेद रूपस्य अर्थस्य बोधः स्यात्, न तु प्रत्ययान्त तदादि प्रतियोगिक भेद रूपस्य अर्थस्य। अतः प्रत्ययान्त तदादि प्रतियोगिक भेद रूपस्य अर्थस्य प्रतिपत्त्यर्थं प्रत्यय पदस्य आवृत्तिः करणीया एव। महोदय अवगतं, परन्तु एवं सर्वत्र व्याख्यानात् इति वक्तुं शक्यते, परन्तु विशेषतः एवं तंत्रपदस्य कथम् उपयोगः? तंत्रपदोपयोगे काचित् उभयार्थकत्व संपादनाय तंत्रपदस्य उपयोगः व्याख्यानात् इति तत्र वक्तुं शक्यते। व्याख्यानं तु अस्माभिः उक्तमेव। अधुना भगवतः पाणिनेः तंत्रेण उभयं विवक्षितम् इत्यत्र किं प्रमाणमस्ति? तर्हि कृत् तद्धित समासः चेति सूत्रे तद्धित ग्रहणं प्रमाणमस्ति इत्युक्तमेव। सर्वत्र एवं द्विधा स्थले पारिभाषिकं पदं तंत्रपदं कथम् उपयुज्यते इति प्रश्नः। सर्वत्र एवं विधस्थलेषु एवं पारिभाषिक पदं तंत्रपदम् उपयुज्यते, तत्र पारिभाषिक पदं तंत्रपदम् इति न। अधुना अक्ष्याः भज्यन्तां भुज्यन्तां दिव्यन्ताम् अक्षपदं पारिभाषिक पदं नास्ति। तत्रापि तंत्रेण अनेकार्थबोधकत्वम् अस्ति। पारिभाषिक पदस्थले एव तंत्रम् अस्ति इति तु न नियमः। यत्र अनेकार्थकत्वं कस्यचित् सकृदुच्चरितस्य पदस्य अभिप्रेतं वर्तते, तत्र आचार्यैः तंत्रेण निर्देशं करोति, आचार्यैः तंत्रेण निर्दिश्यते। अस्माभिस्तु आवृत्त्या एव बोधः क्रियते। अधुना सकृदुच्चरितः शब्दः सकृदेव अर्थं गमयति इति अस्माकम् अध्येतॄणां कृते अवगतम्? आमां महोदय अवगतम्। अन्ये केचन सन्ति? उत्तम जी, अन्ये केचन सन्ति जिज्ञासवः? अस्तु, अहं तु अवगतवान्। अन्यः कश्चन पृच्छेत्। अस्तु, तर्हि अत्रैव समापयामि। आदिशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्।
अत्रैव अद्यतनं व्याख्यानं समापयामि। पुनः श्वः 7 वयं समवेताः भविष्यामः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते